Right, got it? Yeah. व्याजनिन्दालङ्कारः निन्दायाः निन्दयां व्यक्तिः व्याजनिन्देति गीयते विधे स निन्द्यो यस्ते प्राग् एकमेवा आहरत् शिरः आहरत् शिरः आहरत् शिरः निन्दायाः निन्दया व्यक्तिः निन्दया अर्थात् अन्यस्य निन्दनेन निन्दायाः अन्यनिन्दायाः व्यक्तिः नाम अभिव्यक्तिः यत्र भवति तत्र व्याजनिन्दाख्यालङ्कारः एकस्य निन्दां करोति अनेन निन्दनेन अथवा अनया निन्दया अन्यस्य निन्दा अत्र व्यक्तो भवति व्यक्ता भवति अतः अत्र व्याजनिन्दालङ्कारः उदाहरणं किं हे विदे सनिन्द्यो यस्ते प्राग् एकमेव आहरत् शिरः अथवा आहरत् शिरः हरति धातुः हरिण्य हरणे आहरत् विधे सनिन्द्यः विधे नाम हे ब्रह्मन् इति ब्रह्माणम् उद्दिश्य कश्चन संसारे क्लेशम् अनुभवन् वर्तते कश्चन जनः संसारे क्लेशम् अनुभवन् कश्चन जनः ब्रह्माणम् उद्दिश्य एवं वदति हे विदे ब्रह्मन् यः ते प्राक् एकमेव शिरः आहरत् पूर्वं ब्रह्मणः पञ्चशिराणि आसन् अनन्तरं रुद्रः किं कृतवान् ब्रह्मणः एकं शिरः सः छेदितवान् अतः इदानीं चत्वारि शिरांसि ब्रह्मणः इदानीं विद्यन्ते अतः इदानीम् अयं वदति एकं पूर्वं प्राक् पूर्वं सः शिवः हे ब्रह्मन् तव एकमेव शिरः आहरत् एकस्यैव शिरसः कर्तनम् अकरोत् कः कर्तनकर्ता कः शिवः स तु निन्द्यः इति निन्दां करोति तं प्रति कुतः इति चेत् एतावदेव उच्यते तावदेव अत्र यस्ते प्राग् एकमेव आहरत् शिरः सः निन्द्यः तं शिवं निन्दनीयं भवति इदानीं कुतः इति चेत् एकमेव शिरः सः आहरत् तेन इदानीं चत्वारि शिरांसि अवशिष्टानि सन्ति अतः किं भवति संसारं प्रवर्तयति भवान् संसारे वयं स्मः इदानीम् अस्माभिः पुनः अत्यधिकं कष्टम् इदानीम् अनुभूयते एतत् सर्वं कुतः ब्रह्मणः सद्भावात् यदि ब्रह्मा न भवति संसारस्य प्रवर्तयिता प्रवर्तकः कोऽपि न भवति तथा करणीयमासीत् हे शिव त्वया किं कृतं ब्रह्मणः एकमेव शिरः छेदितम् एकमेव शिरः छेदितवान् भवान् एतत् यदा अभूत् एकस्य आहरणेन पुनः चत्वारि शिरांसि अवशिष्टानि सन्ति अतः ब्रह्मा अधुनापि ब्रह्मा जीवति अतः किं करोति सः संसारं प्रवर्तयति अतः अस्माकं पुनः अत्र जननम् अभूत् अत्र जननेन किम् अस्माकं लाभः अस्माकं पुनः कष्टस्य अनुभूतिः यदि ब्रह्मणः हननमेव भवान् यदि कुर्यात् तदानीं ब्रह्मणः अभावात् संसारस्य अभावः अतः अस्माकं कष्टस्य अभावः इति दृष्ट्या सः कश्चन कविः एवं वदति हे विदे सनिन्द्यः यस्ते प्राग् एकमेव आहरत् शिरः इति
एवञ्च एकस्य निन्दया शिवस्य निन्दया अन्यस्य निन्दा अत्र अभिव्यक्ता अन्यस्य ब्रह्मणः निन्दा अत्र अभिव्यक्ता वर्तते अतः अत्र व्याजनिन्दालङ्कारः इति उच्यते एवमेव व्याजनिन्दायाः अपरम् उदाहरणम् एवं विधिरेव विशेषगर्हणीयः करटत्वं रट कस्तवापराधः सहकारतरौ चकारयस्ते सहवासं सरलेन कोकिलेन अत्र विधिरेव विशेषगर्हणीयः हे करट त्वं रट कस्तव अपराधः सहकारतरौ चकारयस्ते सहवासं सरलेन कोकिलेन एवमुच्यते अत्र इदानीं विधेः विधिः वर्तते किल तस्य इदानीं निन्दनं क्रियते अत्र निन्दा कृता वर्तते विधिरेव विशेषगर्हणीयः अयं विधिः वर्तते सः एव विधिपुरुषः कः ब्रह्मा एव अतः विधिपुरुषः विशेषरूपेण गर्हणीयः विशेषरूपेण निन्दनीयो वर्तते सः कुतः हे करट त्वं रट एकस्य पुरुषस्य समीपे वृक्षः आसीत् तस्मिन् वृक्षे सर्वदा काकः तत्र वृक्षे स्थित्वा का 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 इति प्रातरारभ्य सायं पर्यन्तं रटन् आसीत् सः काकः तस्य श्रवणम् अतीव दुःशकम् आसीत् तदानीम् एवं वदति ए काका त्वं रटनं कुरु विशेषरूपेण कर्कशशब्दं करोतु भवान् इति वदति कस्तव अपराधः तव अपराधः कः विधिरेव विशेषगर्हणीयः अयं ब्रह्मा वर्तते किल स एव ब्रह्मा विशेषरूपेण निन्दनीयः यतः सहकारतरौ चकारयस्ते सहवासं सरलेन कोकिलेन सहकारतरौ आम्रवृक्षे कोकिलः निवसति मधुरं गायति तत्रैव भवानपि वासं करोति एवं सहवासं वर्तते तव कोकिलेन सह सहवासं हे काका तव सहवासं कोकिलेन सह वर्तते कोकिलस्य गानमाधुर्यं शृण्वन् अत्यन्तम् आनन्दम् अनुभूतवान् परन्तु तस्मिन्नेव काले भवान् पुनः हे काका भवान् का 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 इति कर्कशरूपेण रटन् वर्तते अतः कोकिलस्य यद्गानं वर्तते मधुरस्वरः यः वर्तते तस्य स्वरस्य आस्वादनं कर्तुं न शक्यते विघ्नः सञ्जातः एवं कः कृतवान् कोकिलमपि सृष्टवान् काकमपि सृष्टवान् सहकारवृक्षस्यापि सृष्टिः कृता तेन ब्रह्मणा एवञ्च एकस्मिन्नेव वृक्षे कोकिलः निवसति तत्रैव काकमपि निक्षिप्तवान् कः ब्रह्मा अतः कोकिलस्य मधुरगानं श्रुत्वा यदि आनन्दम् अनुभवामः इति चिन्तयामः तर्हि अवकाश एव न भवति अयं काकः सर्वदा रटति अतः विघ्नः सञ्जातः एवं सहवासं कः कृतवान् कोकिलेन काकस्य सहवासं कः कृतवान् विधिः ब्रह्मा एव एवं कृतवान् अतः विधिरेव विशेषगर्हणीयः सः विधिः एव अस्माभिः विशेषरूपेण निन्दनीयो वर्तते अतः हे करट त्वं रट अहं काकम् उद्दिश्य निन्दां न करोमि इति वदति हे करट इत्यस्य हे काका त्वं रट त्वं यथेच्छं कर्कशशब्दं करोतु कस्तव अपराधः तव अपराधः अत्र कोऽपि नास्ति यतः
आम्रवृक्षे कोकिलेन साकं सहवासं कृतवान् कः? ब्रह्मा एव। यत्र कोकिलः निवसति तत्रैव काकमपि प्रक्षिप्तवान्। अतः कोकिलस्य स्वरमाधुर्यम् आस्वादयितुम् इदानीं न शक्यते। न शक्यते इति किं कृतवान् यत्र इति विदेः निन्दनं कृतवान्, ब्रह्मणः निन्दनं कृतवान्। अनेन निन्दनेन काकस्य निन्दा अत्र अभिव्यक्ता। अर्थात् काकः कोकिलस्य स्वरमाधुर्य आस्वादनकाले अयं काकः विघ्नं करोति इति काकस्य निन्दा अत्र अभिव्यक्ता वर्तते, अभिव्यज्यते इति निन्दा व्याजेन अन्यस्य निन्दा अत्र अभिव्यक्ता। अतः व्याजनिन्दालङ्कारः विधिरेव विशेषगर्हणीयः करटत्वं रटकस्तवापराधः सहकारतरौ चकार यस्ते सहवासं सरलेन कोकिलेन श्रवणामृतगीर्गणैर्द्विजैः शुभमुख्यै सुखभक्तिर्युतं कमलेष्टतरस्थिरान्तरैः अभिहंसैः परमैरमेचकैः अतहैमवते तटान्तरे बदरीषण्डविशेषमण्डं परमश्रममश्रयं श्रियः सकलज्ञः सददर्श विश्रुतम्। छन्दः अत्यन्तं समीचीनं वर्तते अत्र। कः छन्दः? कति अक्षराणि सन्ति पश्यतु तत्र। 11. 11 and plus 1 12 उपजातिवृत्तम्। अत्र उपजातिवृत्तं द्वयोः वृत्तयोः अत्र समावेशः कृतः। Yes. In one line 11 and second line 12. 12, yes. And then 11 and then 12. अनन्तरम् आक्षेपालङ्कारः। आक्षेपस्वयमुक्तस्य प्रतिषेधो विचारणात्। चन्द्र सन्दर्शय आत्मानम् अथवा अस्ति प्रियामुखम् इति उक्तवान्। आक्षेपालङ्कारः। आक्षेपः इत्यस्य अर्थः कः? अलङ्कारशास्त्रे आक्षेपालङ्कारः इत्यस्य अर्थः कः? स्वयम् उक्तस्य किंचित् विचार्य विचारणात् पुनः तस्य निषेधः यदि क्रियते तर्हि आक्षेपालङ्कारः। अहम् एकवारं भवती अत्यन्तं बुद्धिमती इति प्रथमतः कथनम्। अनन्तरं मास्तु त्वत्तोपि तव पुत्रः बुद्धिमान् वर्तते इति यदि वयं कथयामः तर्हि स्वयमुक्तस्य अर्थस्य निषेधः अत्र विहितः, अनन्तरम् अन्यदुक्तम्। अतः आक्षेपालङ्कारः। स्वयमुक्तस्य विचारणात् यदि प्रतिषेधः क्रियते तर्हि किम्? आक्षेपालङ्कारः। अतः कविः वदति, हे वर्षाकाले मेघेन आवृतः अयं चन्द्रः आकाशे, मेघेन आवृतः, कदाचित् तस्य दर्शनम् अभूत्। तदानीं कविः वदति, हे चन्द्र सन्दर्शय आत्मानं, तव दर्शनं भवेत्, अतः मेघात् बहिरागच्छतु इति उक्तवान्। अनन्तरं मास्तु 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 तव दर्शनं मास्तु, यतः मम गृहे प्रियायाः मुखं वर्तते। अर्थात् चन्द्रादपि अधिककान्तिः मत्प्रियामुखे वर्तते इति स्वयमुक्तस्य तदेव उच्यते। हे चन्द्र सन्दर्शय आत्मानम् इति उक्तवान्। अनन्तरं अथवा अस्ति प्रियामुखं, मम प्रियायाः मुखमेव अहं पश्यामि, तदस्ति, अतः तव दर्शनं मास्तु इति स्वयमुक्तस्य किञ्चित् विचारणं कृत्वा, किञ्चित् विचार्य
तस्य निषेधः कृतः। अतः आक्षेपालङ्कारः स्वयमुक्तस्य अर्थस्य विचारणात् किञ्चित् निमित्तम् अभिसन्धाय प्रतिषेधः आक्षेपो नाम अलङ्कारः। हे चन्द्र आत्मानं दर्शय अथवा प्रियायाः मुखम् अस्ति इति उदाहरणम्। अत्र चन्द्रदर्शनम् आदौ प्रार्थितं। हे चन्द्र सन्दर्शय आत्मानमिति चन्द्रं प्रति प्रार्थनां कृतवान्। तदनन्तरं प्रियामुखस्य आह्लादकारिणः सत्वात् चन्द्रदर्शनस्य आनर्थक्यं विचार्य अयो कुतो वा चन्द्रस्य दर्शनं करणीयं, मद्गृहे एव मत्प्रिया वर्तते, तस्याः मुखम् अत्यन्तं सुन्दरं वर्तते, चन्द्रादपि अत्यन्तं सुन्दरं वर्तते, आह्लादनीयो वर्तते, आह्लादनीयांशः तत्रैव वर्तते, अतः मास्तु चन्द्र इति चन्द्रस्य दर्शनं व्यर्थम् इति आलोच्य सत्वात् चन्द्रस्य दर्शन आनर्थक्यं विचार्य अथवा पक्षान्तरेण निषेधसूचनात् आक्षेपालङ्कारः। अथवा इति उक्तम्। अथवा इत्यस्य अर्थः कः? अथवा नाम चन्द्रदर्शने किमपि अस्माकं प्रयोजनं नास्ति, तस्मादपि अधिक आह्लादः आनन्दः अस्माकं सन्तोषः प्रियायाः मुखदर्शनेनैव भवति इति स्वयमुक्तस्य अर्थस्य प्रतिषेधात् अत्र विचारणात् प्रतिषेधः कृतः। अतः अत्र आक्षेपालङ्कारः। where a certain direction is first given, okay, and then dispensed with on a better consideration of certain circumstances, the figure of speech is called akshepalankara. O moon, show yourself, show thyself. Nahi, there is the face of my beloved is the example. Here the moon is first called upon to appear, and then on better consideration it is dispensed with, because there is the beloved's face to serve the purpose. Okay. अस्याः इदानीम् आक्षेपालङ्कारे विभागाः वर्तन्ते। प्रथम आक्षेपालङ्कारः, द्वितीय आक्षेपालङ्कारः इत्यादिकं वर्तते। अन्यदुदाहरणम् इदानीं दीयते। साहित्यपातो निधिमन्तनर्थं कर्णामृतं रक्षत हे कवीन्द्राः, यत्तस्य दैत्या इव लुण्ठनाय काव्यार्थचोराः प्रगुणीभवन्ति। गृह्णन्तु सर्वे यदि वाप्यथेच्छं, नास्ति क्षतिः कापि कवीश्वराणां, रत्नेषु लुप्तेषु बहुष्वमर्त्यैः, अद्यापि रत्नाकर एव सिन्धुः इति वर्तते। कश्चन कविः एवं वदति। कविः किं कृतवान्? काव्यं कृतवान्। स्वकीये काव्ये यो अर्थः प्रतिपादितः, यश्च अलङ्कारः अत्र स्थापितः, तम् अलङ्कारं वा अथवा अर्थं वा अन्यः कविः स्वीकृत्य सः एव ग्रन्थं काव्यम् अरीरचते, रचितवान्। तदानीम् अयं कविः वदति, साहित्यपाथोनिधिमन्तनोत्तं कर्णामृतं रक्षत हे कवीन्द्राः। साहित्यपाथोनिधि इत्यस्य साहित्यसमुद्रः इत्यर्थः। साहित्यसमुद्रस्य मन्थनं मया कृतं। तेन मन्थनेन उत्तम किं? तेन मन्थनेन उत्पन्नं किं? कर्णामृतम्, अत्यन्तं सुन्दरं काव्यं समुत्पन्नम्। हे कवीन्द्राः तद् रक्षत, तादृशकाव्यं रक्षत इति प्रथमम् उक्तवान्। कुतः? यत्तस्य दैत्या इव लुण्ठनाय कर्ण काव्यार्थचोरा प्रगुणीभवन्ति। यतः तस्य इदानीं यथा पाथोनिधिमन्थनोत्तम् अमृतं,
समुद्रमथनात् उद्भूतं यद् अमृतं वर्तते तस्य लुण्ठनं कैः कृतं दैत्यैः Lunthanam means आकर्षणम् to अपहरणम् paharan. अपहरणं कैः कृतं Дайте. दैत्यैः दैत्यैः तद्वदेव साहित्यसमुद्रस्य मन्थनेन मया यन्निर्मितं काव्यं तत्काव्यम् अन्यैः कवीन्द्रैः अपहृतम् काव्यामृतम् इति अतः कर्णामृतम् इति उक्तम् कर्णामृतं किं काव्यमेव अमृतम् इत्यस्य अमृतम् इत्यपि अर्थः उपलभ्यते उभयोः अत्र सम्बन्धः भवति यत् तस्य दैत्या इव लुण्ठनाय दैत्याः अमृतं यथा लुण्ठनं कृतवन्तः अपहरणं कृतवन्तः तद्वदेव अत्र काव्यार्थचोराः प्रगणीभवन्ति बहवः काव्यार्थचोराः वर्तन्ते इति उक्तं प्रथमतः एवमुक्तं कविः स्वस्य काव्यस्य विषयान् अपहृत्य अन्यः स्वकीयकाव्ये तत्सर्वं स्थापितवान् तद्दृष्ट्वा एवमुक्तवान् प्रथमतः अनन्तरं वदति गृह्णन्तु वा सर्वे यदि वा यथेच्छम् अथवा सर्वे अन्ये कवयः यथेष्टं मत्काव्ये यद्यद्वर्तते तत्सर्वं स्वीकुर्वन्तु अपहरणं कुर्वन्तु नाम यथेच्छं स्वीकुर्वन्तु नास्ति क्षतिः क्वापि कवीश्वराणाम् अस्मादृशानां कवीश्वराणां कापि क्षतिः न भवति कुतः न भवति क्षतिः न भवति कुतः रत्नेषु लुप्तेषु बहुश्वमर्त्यैः बहवः मानवाः किं कृतवन्तः समुद्रं प्रविश्य तत्र विद्यमानानि रत्नानि आहृतवन्तः विद्यमानानि रत्नानि स्वीकृतवन्तः बहवः मानवाः प्राचीनकालादपि समुद्रं प्रविश्य तत्र यत् रत्नम् उपलभ्यते तत् स्वीकृतवन्तः कति जनाः सहस्रसङ्ख्याकाः जनाः एवं कृतवन्तः अथापि किं समुद्रे इदानीं रत्नानि न सन्ति वा अधुनापि सन्ति एव अतः अधुनापि समुद्रस्य रत्नाकरः इति नामधेयं किं लुप्तं वा नैव लुप्तम् अद्यापि समुद्रस्य रत्नाकर इत्येव व्यवहरन्ति रत्नानाम् अभावः समुद्रे इदानीमपि नास्ति अतः तथैव अद्यापि रत्नाकर एव सिन्धुः अतः अद्यापि अयं समुद्रः रत्नाकरः इत्येव व्याहृतो वर्तते सर्वैः आदृतो वर्तते अतः इति स्वयमुक्तस्य अर्थस्य विचार्य प्रतिषेधनम् अत्र कृतं स्वयं किम् उक्तवान् आरम्भे हे कवीश्वराः अन्ये केचन सन्ति काव्यं काव्यार्थम् अपहरन्ति अतः जाग्रत जाग्रत इति प्रथमम् उक्तवान् अनन्तरं किं वदति विचार्य हे भवतु नाम तैः अपहारः भवतु परन्तु अस्माकं यत् काव्यं वर्तते तस्मिन् काव्ये इतोपि बहूनि रत्नानि रत्नतुल्यानि वाक्यानि अलङ्कारविशेषाश्च अस्मिन् काव्ये प्रतिभासन्ते अतः अस्माकं काव्यस्य हानिः कदापि न भवति अद्यापि मम काव्यं दृष्ट्वा काव्यरत्नम् इत्येव व्यवहरन्ति इति अनन्तरं स्वयमुक्तस्य अर्थस्य विचारणात् पुनः प्रतिषेधः कृतः अतः अत्र आक्षेपालङ्कारः साहित्यपातो निधि मन्थनोत्तम कर्णामृतं रक्षत हे कवीन्द्राः यत्तस्य दैत्या इव लुण्ठनाय काव्यार्थचोरा प्रगणीभवन्ति गृह्णन्तु सर्वे यदि वा यथेच्छं नास्ति क्षतिः कापि कवीश्वराणां रत्नेषु लुप्तेषु बहुष्वमर्त्यैः अद्यापि रत्नाकर एव सिन्धुः इति हरये नमः।
Three.